गङ्गे यमुनारी सरस्वती नर्मदे सिन्धु कावेरी जले कुरुक्षेत्रे गङ्गायां प्रभाति पुष्कराणि सर्वैकानां कामं काण्डं जन्मदिव्या गन्धादोषमनारायणि सर्वदेवानां चन्दनं सिन्धुरेव प्रार्थना सुखना सुभा सप्राम्यं प्रयान्ति सुगन्धानि च मालति च पुष्पं प्रयामि दुर्वादेवधराकृतनमब्रह्मदेवाय ब्राह्मणहिताय च वरिदाय कृष्णगोविन्दाय नमो नमः विश्वनाथादित्यादि नवग्रह চন্দ্রসূর্যের সূর্যম। সবগুলো ভাই শোনো, মোর কথা শোনো। এই শোনো, এই মোর কথা শোনো। ସବୁ ଲୋକ ହାତ ଯୋଡ଼ আর এক কে নিম। ସବୁ ଲୋକ আগলে যারা কে সেলে মা যারা কিছু দিবা বেলে সে তাকে সে এক কুস্তি দেবে মা। বুঝলে? এক কে নিম লেগে দিও। পূজা সরলা বলে এক লেগে দিও। হ্যাঁ, চল কর। हरि ओम नमः श्री भगवत वासुदेवाय पिताय तुभ्यमहं वरः। ॐ अपवित्रं पवित्रं सर्वगत ततस्पिपासस्पुण्डर्यं सर्वहन्तर्शुचि पापहं पापकर्माणि पापात्मा पापसम्भवं त्राहि पुण्डरीकाय सर्वपापं हर। हरि ओम। वटमन्त्रस्य ब्रह्मा ऋषि गायत्री छन्द वटु देवता वटुग्रहण तस्य श्याम पद्माख्य पितवाससं कदम्ब मालिनं कृष्णं ध्यायते नास्ति दुर्गते। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनं मङ्गला श्रीहरिनित्यं सर्वकार्येषु माधव। ॐ वटुधारण निजवाता श्रीकृष्ण श्याम पद्माख्य पितवाससां कदम्ब मालिनं कृष्णं ध्यायते नास्ति दुर्गति। ॐ आसन मन्त्रस्य मेरुपृष्ठऋषिषड्छन्दः श्रीकूर्म देवता अनन्तबीजं पृथिवी शक्ति अन्तरिक आसन शुद्धये प्रसिद्ध्या ध्वसलोकं सर्वदेवतानां ब्रह्मा विष्णु महेश्वर इन्द्रादि तद्दिवालं चन्द्र सूर्य अष्टादश मातृगण नवग्रह देवतानां ग्राम देवतानां स्थान देवतानां सरस्वती मातायं तुभ्यं एषं नमः श्री दशदिग पादेन दशदिग पाद मा वाहि दशदिग पाद एषं आसन उपविष्ट आसनानि पादार्चनाय पादार्चनाय मा वाहि पादार्चनाय अत्रागछ यगछ यति कुरु मम पूजा ग्रहाणं विनिर्वाम्। ॐ सर्वमङ्गलमङ्गलं सदाशिवार्थसाधिके शरणं गौरी नारायणी नमस्ते। गङ्गे गोदावरी रेवा पयस्ति जमुना तथा नर्मदा सिन्धु कावेरी जलेस्मिन् सन्निधं कुरुक्षेत्रे गङ्गायां प्रभाति पुष्कराणि जगेश्वरी सर्वैशानं तामहं प्रदेशेषु। ॐ हरि ओं नमः श्री भगवत वासुदेवाय सिन्दूरे वपुं गन्धद्वारं धरादित्यं नित्यपृष्ठं करिष्यामि सर्वैशानं काम्यं प्रतिक्रियम्। ॐ सिन्दूरे वप्राधन प्रतयन्ति कृतस्य धार परुषो नवाजनस्कष्टबिन्दुपिण्डमानं जाति पुष्पस्य गन्धानि पुष्पं पयामि दुर्वादिवदराके नमः श्री भगवत वासुदेवाय। ॐ भोरासि भूमिरासि दितिरासि विश्वदायं विश्वस्य भुवनस्थं प्रतिमायं प्रतिमायं धान्यमसि धनुर्यज्ञं पवित्रमन्तस्यादिवकलसु महद्वा विसन्धिदेव पुनरुजनिवर्तं वरुणदेवाय वरुणदेवमावाहि वरुणदात्राय इन्द्रादिदेवाय ग्रामदेवताय नमः। ग्रामदेवताय मावाहि ग्रामदेवताय अत्रागछ। ॐ नमः श्री भगवत वासुदेवं पूज्यार्थे वरुणाय नमः। वरुणामावाहि वरुणात्राय दशदिगपालाय दशदिगपालाय दशदिगपालयात्राय ग्रामदेवताय नमः। ग्रामदेवताय मावाहि ग्रामदेवताय अत्राय श्रीखण्डं चन्दन दिव्यं गन्धार्धसमनारम् आग्र्यं सर्वदेवानं चन्दनं प्रतिक्रियं सिन्दूरे प्राधन सुघना सुवाससाम्यं प्रत्यन्तिकृतस्य दारुरुसुनाजनस्कष्टबिन्दुबिन्दमानं जातिपुष्पसुगन्धानि शङ्मालविजमुज पुष्पं पयामि दुर्वादेवधरागे नमो ब्रह्माण्डदेवाय ब्राह्मणहिताय च जगदिदाय कृष्णं गोविन्दाय नमो नमः। दीपं ज्योति परं ज्योति दीपं ज्योतिर्नामं दीपमानवपाकं दीपयं प्रियं धूपं नम वनस्पतिरसदिव्यध्यान्नादुसुमनाः आग्र्यं सर्वदेवानां धूपयं प्रियं बोधिपदेवरूपस्यं कर्म सागिरिकृतं यावत् कर्मं समाप्य सन्तावत् स्वस्त्यो। ॐ हरि ओं नमः शिवाय। गणनारायण रुद्रे अम्बिका भास्करी भिन्न भिन्न नगरदयं पञ्चुदेवाय नमो नमः। ॐ कलशस्य मुखे रुद्रं कण्ठे विष्णुं प्रकृतिरारेश्य ब्रह्मा मध्ये मातृगणं सप्त सप्त दिव्य उदरे सर्वतीर्थानि चिन्तयित्वां प्रयोजयेत्। ॐ गणनाथ गणपति हवामहे निधिनाथ निधिपति हवामहे प्रियनाथ प्रियपति हवामहे वसु मम गणपतये नमः गणपतये मावायिनि गणपतये त्राय। ॐ वरुणस्य नमः वरुणरोध नमः वरुणाय नमः वरुणाय मावायिनि वरुणाय वद्राय। ॐ इन्द्रादिजमदरितं वरुणाय वरादिकं शङ्कर पद्मजनिर्माणं इन्द्रादिजन्तिवाय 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 वद्राय। ॐ आकुण्ठेन सर्वर्तमानं आदित्यादिनाममावायित्यादिनामवाय ॐ स्थानस्य नमस्तु पन्द्रुकसुतुर्गाय स्थानकामपदेशरामङ्गलकारिणि ॐ प्रथमे शैलपुत्री च द्वितीये ब्रह्मचारिणि द्वितीये चन्द्रघण्टां च चतुर्थे कुष्माण्डं पञ्चमे स्कन्दमाता षष्ठे कात्यायनी सप्तमे कालरात्रि च महालक्ष्मी अष्टमे नवदशी नवदुर्गा प्रकृतिदा एषं नवसि ग्रामदेवतायै उद्गमं हरव घटपूजितमाय घटपूजितमावाय घटपूजित पञ्चदेवाय पञ्चदेवतमावाय पञ्चो देवताय त्राणे बन्धद्वारं धराधिष्ठं नित्यपृष्ठं करिष्यणीश्वरीश्वर वैश्वानं सामं प्रतिष्ठ्य। ॐ गणेशाय नमः ॐ नारायणाय नमः ॐ नमः श्री भगवत वासुदेवाय नमः ॐ नमः श्री दशदिगपालाय नमः ॐ वरुणाय नमः ॐ श्री सूर्यभिनवग्रहाय नमः ॐ नमः श्री ग्रामदेवताय तुभ्यमं वरः ॐ जवा कुसुमसका सङ्कश्च महादुदिदन्तुरि सर्वपावनं प्रणवसिदिवागस्य सूर्यदेवाय तुभ्यमं वरः। ॐ पयोदधिवृतश्चैव मधुशर्करायव च पञ्चामृतजलस्नानेन पञ्चदेवताय पञ्चामृतजलस्नानमावाय पञ्चदेवता पञ्चामृतजलस्नानम् अत्रागत यगतयतिष्ठाधिष्ठानम् ॐ तत्परे सुन्दरानं स्नानेन ॐ गङ्गा गोदावरी रेवा पयस्ति जमुना तथा नर्मदा सिन्धु कावेरी जले श्री शङ्करं प्रवासे पुष्कराणि जयेश्वरि सर्वैषाणां स्वामिनां प्रियम्। ॐ दीपं ज्योति परं ज्योति दीपं ज्योतिर्जनार्दनं दीपं हरम पापं दीपयं हृदयम्। ॐ बोधिपदेवरूपस्यं कर्म साखिविघ्नकृतं यावत् कर्मं समाप्यस्यं तावदस्तिरोधभव। ॐ धूपं नमः वनस्पतिरसदेव्योऽगन्धागृसुतमाहारम् आग्रेयं सर्वदेवानां धूपयं नमस्ते भगवत वासुदेवाय तुभ्यं सन्तकारभुजगशयनं पद्मनाभसुरेशं विश्वधारगगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं सुगिरिध्यानगम्यं वन्दे विष्णो भवभयहरं सर्वलोकैकनाथं मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनं मङ्गलं श्रीहरिनित्यं सर्वकार्येषु माधव अखण्डमण्डलाकारं व्याप्तजेनं चराचरतत्त्वदर्शिनं तस्मै श्रीगुरवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परमब्रह्मं तस्मै श्रीगुरवे नमः। ॐ अज्ञानतिमिरजं ज्ञानं संस्कारं चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। वन्दे देवमावतुलगुं नरवन्दे चरणं वन्दे कलाशशिखर वन्दे कृष्णं पदे वन्दे श्रीकृष्णाय वन्दे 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 शिवशङ्करं नां वैकुण्ठे योगिनां हृदयस्तुमभक्तादसदायति तज्ज्ञानं ब्रह्मानन्दं परमशिवं केवलज्ञानमूर्तितत्त्वचेतं त्रिगुणायतं सद्गुरुं नमामि। हरि ओं नमः श्री भगवते लक्ष्मीनारायण उमामहेश्वरं सतीशिवं नवग्रहदेवता ग्रामदेवताय नमः। ग्रामदेवते ग्रामदेवते पञ्चदेवायं योग्यमहं वरदभवम्। शुक्लां वरदाविष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवरध्याय सर्वविघ्नं प्रदाते।